अस्माभिरिदानीं नियमः उच्यते, परन्तु ततः पूर्वं किञ्चित् वक्तव्यमासीत्। तदिदानीं प्रथमं वक्ष्यामि। क्वचिदेव शब्दं विना अपि नियमप्रतीतिः तदुक्तं भाष्ये अभक्षो ग्राम्यकुक्कुटः अभक्षो ग्राम्यसूकरः गम्यते एतद् आरण्यको भक्ष्य इति। क्वचित् एव शब्दं विनापि नियमार्थ प्रतीतिः पूर्वमेव उक्तम्। एव शब्दस्य द्योतकत्वात् क्वचित् एव शब्दं विनापि नियमः अवधारणं प्रतीयते इति। अत्र पुनः तदेव उच्यते। क्वचित् एव शब्दं विनापि नियमप्रतीतिः तदुक्तं भाष्ये अभक्षो ग्राम्यकुक्कुटः इत्युक्ते गम्यते एतद् आरण्यो भक्ष्य इति। सर्वं वाक्यं सावधानम् इति च। तत्र भाष्ये साधुशब्दानां ज्ञानार्थं साधुशब्दानां वा उपदेशः कर्तव्यः, असाधुशब्दानां वा उपदेशः कर्तव्यः, उभयनिर्देशो वा उभयोपदेशो वा कर्तव्यः इति संशयः जातः। तत्र उक्तं यदि साधूनां शब्दानाम् उपदेशः क्रियते तर्हि ततो भिन्नाः शब्दाः असाधवः इति ज्ञायन्ते एव। अथवा असाधुशब्दानाम् उपदेशे तु अन्ये साधवः इति जानीमः। यथा कथञ्चित् उभयोपदेशो न कर्तव्यः, अन्यतरोपदेशेन कृतं स्यात् इत्युक्तं भाष्यकारेण। अन्यतरोपदेशेन कृतं स्यात्। यदि असाधुशब्दाः उपदिश्यन्ते अथवा साधुशब्दाः उपदिश्यन्ते उभयोः उपदेशः न आवश्यकः इति। तत्र प्रथमं तावत् भक्ष्यनियमेन अभक्ष्यप्रतिषेधः गम्यते इत्युक्त्वा पञ्चपञ्चनखाः भक्ष्याः इत्युक्ते इतरे अभक्ष्याः इति गम्यते इत्युक्त्वा साधुशब्दानाम् उपदेशेन असाधुशब्दानामपि ज्ञानं भवति इत्युक्तं। तदनन्तरम् अभक्ष्यप्रतिषेधेन भक्ष्यनियमः गम्यते इत्युक्तं। तत्र इदम् उदाहरणम्। अभक्ष्यप्रतिषेधेन भक्ष्यनियमः गम्यते इति। अभक्षो ग्राम्यकुक्कुटः अभक्षो ग्राम्यसूकरः इत्यपि तत्र वर्तते। अभक्षो ग्राम्यकुक्कुटः अभक्षो ग्राम्यसूकरः इत्युच्यते। ग्रामे कुक्कुटाः वर्तन्ते, अस्माकं गृहेषु वर्तन्ते कुक्कुटाः, सूकराः अपि कुत्रचित् वर्तन्ते। तेषाम् अस्माभिरेव संवर्ध्यन्ते इत्यतः स्यात् तेषां भक्षणं न युक्तम्। अतः उच्यते अभक्षो ग्राम्यकुक्कुटः इत्यादि। तेन च अभक्ष्यनियमेन भक्ष्यप्रतीतिः जायते। आरण्यकाः भक्ष्याः इति। अरण्येपि कुक्कुटाः वर्तन्ते, सूकराः अपि वर्तन्ते। तेषां भक्षणे नास्ति दोषः इति। तत्र च भक्ष्यो ग्राम्यकुक्कुटः भक्ष्यो ग्राम्यसूकरः इत्येव उच्यते। ग्राम्यकुक्कुट एव अभक्ष्याः इति न उच्यते। ग्राम्यकुक्कुटाः एव अभक्ष्याः इति न दृश्यते। तत्र एवकारः नास्ति। एवकार अभावेपि तत्र नियमप्रतीतिः वर्तते। ग्राम्यकुक्कुटाः एव अभक्ष्याः, आरण्यकाः भक्ष्याः इति। एतावत्पर्यन्तं तत्र सर्वं वाक्यं सावधानं तदपि पठितमेव। इदानीं प्रकृतं लोके व्यवायामिषमद्यसेवा इत्यादौ किमुक्तम् अस्माभिः? मैथुनं, मत्स्यमांसादीनां भक्षणं, मद्यम् इत्यादीनां सेवाः इत्युच्यते।
तत् प्रत्येकमुच्यते मैथुनं मत्स्यमांसादीनां भक्षणं मद्यपानम् इत्यादयः लोके सर्वस्य जन्तोरपि रागात् प्राप्ताः। तत्र चोदना नास्ति, तत्र नियमः, तत्र विधिः नास्ति। यद्य अपूर्वत्वं वर्तते तत्रैव विधिः, अत्र विधेः आवश्यकता नास्ति। अतः नियमार्थं विधेः आवश्यकता नास्ति। यदि विधेः आवश्यकता नास्ति तर्हि ऋतो भार्यामुपेयात् हुतशेषं भक्षयेत् सौत्रामण्या सुराग्रहान् गृह्णाति इत्यादीनां किं प्रयोजनम् इत्याकाङ्क्षायां तत्र उक्तं नियमार्थं भवति। व्यवस्थितिः तेषु इति। तेषु व्यवस्थितिः मैथुनविषये, मत्स्यमांसादि भक्षणविषये एवं मद्यपानविषये च व्यवस्थितिः उच्यते। तत्र नियमः उच्यते। कथं नियमः? विवाहितायाम् एव, तद्वत् हुतशेषम् एव, सौत्रामणियागे एव इत्यादिरीत्या किमुच्यते? नियमः उच्यते, व्यवस्थितिः उच्यते। तदनन्तरम् अन्यासु आसु निवृत्तिः इष्टा। अन्येषु मैथुनेषु अन्येषु अन्यत्र यागाद अन्यस्मिन् काले मांसभक्षणे तद्वत् सौत्रामणियागाद अन्यत्र मद्यपाने च निवृत्तिः इष्टा। न कर्तव्यम् इत्येव तत्र इष्टं भवति। तदेव नियमः इति उच्यते। तत्र उक्तमेव मया पुनरुच्यते। अत्र ऋतौ भार्यामुपेयात् इत्यत्र च त्रिविधः नियमः। ऋतावेव भार्याम् उपेयात्, ऋतौ भार्याम् उपेयात् एव भार्यामेव उपेयात् इति त्रिविधः नियमः। ऋतौ भार्यां न उपेयात् तर्हि दोषः। ऋतुभिन्ने काले चेत् तत्रापि दोषः। अन्यां स्त्रियां प्राप्यते तर्हि तत्रापि दोषः इति त्रिविधः नियमः। तल्लङ्घने च दोषः अनिष्टः तत्र। तद्वत् हुतशेषं भक्षयेत् इत्यत्रापि हुतशेषं मांसं भक्षयेत्, तथा च हुतशेषम् एव मांसं भक्षयेत् इति एवकारः तत्र वक्तव्यं। हुतशेषम् एव मांसं भक्षयेत्। अन्यस्मिन् समये मांसभक्षणं न युक्तं, मांसभक्षणं दोषयुक् एव। तद्वत् सौत्रामणियागे एव सुरापानं कुर्यात्। अन्यस्मिन् काले कुत्रापि सुरापानं न कार्यम् इति नियमः तत्र क्रियते इत्युक्तम्। एवञ्च आलङ्कारिकैः उक्तं, भागवतश्लोकेऽपि उक्तं। तत्र एव शब्दं विनापि एवार्थः द्योत्यते, तेन च एव शब्देन च नियमः क्रियते। तत्र अयं संशयः, नियमो वा परिसंख्या वा अत्र प्रवर्तते इति। तत्र भार्यां विवाहितायां तदाह व्यवस्थितिरिति तेषु पुनः प्रापणम् इत्यर्थः। किं पुनः प्रापणं? तेषु पुनः प्रापणं, रागतः प्राप्त एव पुनः प्रापणं। पुनः केन प्रापणं? ऋतो भार्यामुपेयात् इत्यनेन पुनः प्रापणं मन्यते। वस्तुतः पुनः प्रापणं नास्ति, प्रापणे नियम एव क्रियते। नियमस्य अन्यनिवृत्तिफलकत्वादाह, नियमेन च अन्यनिवृत्तिः क्रियते। अन्यनिवृत्तिः नियमे फलं। तदेव उच्यते आसु निवृत्तिरिष्टेति अन्येषु
ഭാര്യായാः അന്യേഷു ഹുതശേഷാത് അന്യത്ര സൗത്രാമണിയാഗാത് അന്യത്ര ഇത്യാദി അന്യേഷു ഇത് ശേഷഃ. തദുക്തം വിധിരത്യന്തമപ്രാപ്തൗ നിയമപാക്ഷികേ സതി തത്ര ച അന്യത്ര ച പ്രാപ്തൗ പരിസംഖ്യേതി ഗീയതേ ഇതി. വിധിഃ വർത്തതെ, ഇദാനീം നിയമഃ ഉക്തഃ, നിയമോപി വർത്തതെ, തതഃ പരം പരിസംഖ്യ അപി വർത്തതെ. ഉക്തേഷു ഉദാഹരണേഷു നിയമോ വാ പരിസംഖ്യാ വാ ഇതി സംശയഃ സ്യാത്. തഥാ ച വിധിഃ നിയമഃ പരിസംഖ്യ ഇത്യേതേഷാം പ്രത്യേകം ലക്ഷണം അത്ര പ്രതിപാദ്യത്തെ. വിധിരത്യന്തമപ്രാപ്തൗ, അത്യന്തമപ്രാപ്തൗ വിധിഃ യസ്യ കസ്യാപി കാര്യസ്യ ഇതഃ പൂർവം ജ്ഞാനം നാസ്തി താദൃശം കാര്യം യദി ഉച്യത്തെ ഉപദിശ്യത്തെ തർഹി തത്ര വിധിഃ. വിധിഃ അത്യന്തമപ്രാപ്തൗ, ഇതഃ പൂർവം അപ്രാപ്തമേവ അസ്മാകം ജ്ഞാനം നാസ്തി തത് യദി ഉപദിശ്യത്തെ തർഹി തത്ര വിധിഃ. സ്വർഗകാമോ യജേത ഇത്യുച്യത്തെ. സ്വർഗകാമോ യജേത ഇതി വേദവാക്യാത് പൂർവം സ്വർഗം പ്രതി യാഗസ്യ കാരണത്വം അസ്മാഭിः ജ്ഞാതം ന ഭവതി. സ്വർഗകാമോ യജേത ഇതി ശ്രൂയത്തെ, സ്വർഗകാമോ യജേത ഇതി വാക്യം വർത്തത്തെ. തസ്യ ജ്ഞാനാത് പൂർവം, തസ്യ ശ്രവണാത് പൂർവം സ്വർഗം പ്രതി യാഗസ്യ കാരണത്വം ന അസ്മാഭിः ജ്ഞാതം. അതഃ അത്യന്തമപ്രാപ്തിഃ. അത്യന്തമപ്രാപ്തിഃ തത്ര വർത്തത്തെ ഇത്യതഃ സ്വർഗകാമോ യജേത ഇതി വാക്യം വിധിർഭവതി, വിധിവാക്യം ഭവതി. സ്വർഗകാമോ യജേത ഇത്യേതത് വിധിവാക്യം ഭവതി. നിയമ പാക്ഷികേ സതി, പാക്ഷികേ അപ്രാപ്തൗ നിയമഃ. പാക്ഷികേ പാക്ഷികേ ഏകസ്മിൻ പക്ഷേ അപ്രാപ്തിഃ, തഥാ ച പാക്ഷികപ്രാപ്തിരപി വർത്തത്തെ. യത്ര പാക്ഷികഃ അപ്രാപ്തിഃ തത്ര നിയമഃ. തത്ര വ്രീഹീൻ അവഹന്തി ഇത്യുച്യത്തെ. വ്രീഹീൻ അവഹന്തി. യാഗാർത്ഥം ധാന്യം ആവശ്യകം. തത്ര ധാന്യസ്യ തുഷാപനയനം ച കർത്തവ്യം. യാഗാർത്ഥം ആവശ്യകസ്യ ധാന്യസ്യ തുഷാപനയനം ആവശ്യകം. തുഷാപനയനം ച നഖവിദളനേന കർത്തും ശക്യം. ഉലൂഖലേ സ്ഥാപയിത്വാപി ആഹനനേന ച കർത്തും ശക്യത്തെ. തത്ര വ്രീഹീനാം തുഷാപനയനം ആവശ്യകം. തത് തുഷാപനയനം ച നിസ്തുഷീകരണം ച, നിസ്തുഷീകരണം ഇതി അത്ര ഉച്യത്തെ. നിസ്തുഷീകരണം ച നഖവിദളനേന ആവഹനനേന, അവഹനനം ഉലൂഖലേ ക്ഷിപ്യ അവഹനനം തേന ഉഭയപ്രകാരേണ കർത്തും ശക്യത്തെ. തഥാ ച ഉലൂഖലേ സ്ഥാപയിത്വാ അവഹനനേന തുഷാപനയനം പാക്ഷികം അപ്രാപ്തം. നഖവിദളനേനാപി കർത്തും ശക്യത്തെ ഇത്യതഃ തത്ര കിം വർത്തതെ, പാക്ഷിക അപ്രാപ്തിഃ വർത്തതെ. തത്ര പാക്ഷിക അപ്രാപ്തൗ നിയമഃ ഉച്യത്തെ. കീദൃശः നിയമः ഉച്യത്തെ? അവഹനനേനൈവ തുഷാപനയനം കർത്തവ്യം ഇതി. തുഷാപനയനകരണേ അവഹനനം വർത്തते, परन्तु नखविदलनेनापि कर्तुं शक्यते इत्यतः അവഹനനസ്യ പാക്ഷിക അപ്രാപ്തിഃ വർത്തते. തത്ര പാക്ഷിക അപ്രാപ്തൗ വ്രീഹീൻ അവഹന്തി ഇത്യുക്തത്വാത് തത്ര വ്രീഹീൻ അവഹന്തി ഇത്യുക്തത്വാത് തത്ര നിയമഃ ക്രിയത്തെ. അവഹനനേനൈവ തുഷാപനയനം കർത്തവ്യം, നിസ്തുഷീകരണം കർത്തവ്യം, ന നഖവിദളനേന. അവഹനനേന കൃതേ ഏവ പുണ്യം സ്യാത്.
अन्यथा दोषः स्यात् इति नियमः क्रियते इति। तत्र विधिरत्यन्तम् अप्राप्तौ नियमपाक्षिके सति तत्र च अन्यत्र च प्राप्तौ परिसङ्ख्येति गीयते। अत्र स्वर्गकामो यजेत इति यजेत इति विधिः। क्षुत्प्रतिघातो यद्यपि तद् अनन्तरं नखविदलनेन अवहननाभ्यां व्रीहेः निस्तुषीकरणं प्राप्तं तत्र अवहननेन निस्तुषीकरणं पुण्यजनकम् इति व्रीहीन् अवहन्ति इत्यनेन नियम्यते तत्रापि नियमः इति। अनन्तरं परिसंख्या परिसंख्या कथं तत्र च अन्यत्र च प्राप्तौ यत्र उच्यते तत्र अन्यत्र च प्राप्तौ परिसंख्येति गीयते। यत्र प्राप्तिः अन्यत्र प्राप्तिः कुत्र इत्युच्यते। क्षुत्प्रतिघातो यद्यपि शशकादिमांसैः श्वादिमांसैश्च भवति तथापि शशकादिमांसैरेव कर्तव्यः इति परिसंख्यायते पञ्चपञ्चनखाभक्ष्याः इत्यनेन। तथा च परिसंख्यायाः उदाहरणं पञ्चपञ्चनखाः भक्ष्याः इति। परिसंख्यायाः उदाहरणं पञ्चपञ्चनखाः भक्ष्याः इति। भक्षणं नाम किं? भक्षणं किमर्थम् उपादीयते? क्षुत्प्रतिघातार्थम् उपादीयते। तदेव उच्यते क्षुत्प्रतिघातः यद्यपि शशकादिमांसैः श्वमांसादिभिरपि कर्तुं शक्यं। भक्षणं नाम क्षुत्प्रतिघातार्थम् उपादीयते इति भाष्यकारेण उक्तं। तत्र शशकादिमांसैः क्षुत्प्रतिघातः कर्तुं शक्यते। श्वमांसादिभिरपि यस्य कस्यचन जन्तुनः मांसेन किं कर्तुं शक्यं? क्षुत्प्रतिघातः कर्तुं शक्यते। तदानीं च किमर्थं पञ्चपञ्चनखाः भक्ष्याः इत्युच्यते इति चेत् तत्र परिसंख्या इत्युच्यते। परिसंख्या पञ्चपञ्चनखाः भक्ष्याः इति वाक्यं। पञ्चनखाः पञ्चनखाः येषां ते पञ्चनखाः पञ्चनखाः पञ्च भक्ष्याः पञ्चनखाः पञ्च जीविनः भक्ष्याः इति। शशक शल्यगी गोध खड्गी कूर्मोध पञ्चमः इति पञ्चपञ्चनखाः। शशक शल्यगी गोध खड्गी कूर्मः इति पञ्चनखाः भक्ष्याः इत्युच्यते। एवं तत्र च अन्यत्र च प्राप्तौ भक्षणं तत्र प्राप्तं। कुत्र प्राप्तं? पञ्चनखेषु पञ्चपञ्चनखेषु प्राप्तम्। अन्यत्र च प्राप्तं श्वमांसादिषु च प्राप्तं। तत्र परिसंख्या। पञ्चपञ्चनखाः भक्ष्याः इत्युच्यते। तद् वाक्यं च न नियमः इत्युच्यते अपि तु परिसंख्या। कथं परिसंख्यायाः तत्र लक्षणं? तत्र च अन्यत्र च प्राप्तौ परिसंख्या। पञ्चनखाः भक्ष्याः इत्युच्यते। तेषां भक्षणं प्राप्तिः अन्यत्र प्राप्तिः श्वमांसादिष्वपि प्राप्तिः। एवञ्च यत्र उच्यते तत्र प्राप्तिः अन्यत्रापि प्राप्तिः वर्तते। तत्र च अन्यत्र च प्राप्तौ परिसंख्येति गीयते। तथा च पञ्चपञ्चनखाः भक्ष्याः इत्येतत् परिसंख्यावाक्यं भवति। एवञ्च विधिरत्यन्तम् अप्राप्तौ यत्र इतः पूर्वं प्राप्तिः नास्ति, इतः पूर्वम् अस्माकं ज्ञानं नास्ति, तादृशं वाक्यं तत्र विधिः। स्वर्गकामो यजेत इत्युच्यते। स्वर्गं प्रति यागं कारणमिति न ज्ञानमस्माकं नास्ति। अतः अपूर्वविधिः। अतः तस्य विधिशब्देन ग्रहणम्। पाक्षिके अप्राप्तौ नियमः। व्रीहि
तस्य निस्तुषीकरणम् आवहनेन कर्तुं शक्यते, नखविदलनेन च कर्तुं शक्यते। यदि नखविदलनेन क्रियते तर्हि तत्र अवहननं नास्ति, अतः पाक्षिके अप्राप्तिः। तत्र नियमः क्रियते अवहननेन एव निस्तुषीकरणं कर्तव्यम् इति। तत्र च अन्यत्र च प्राप्तौ परिसङ्ख्येति गीयते। पञ्चपञ्चनखाः भक्ष्याः इत्युच्यते। भक्षणं क्षुत्प्रतिघातार्थमुपादीयते इत्यतः तेषां भक्षणं प्राप्तम्, अन्येषामपि जन्तूनां भक्षणं प्राप्तम्। अत्र पञ्चपञ्चनखाः भक्ष्याः इत्युक्तौ अन्यत्र तत्र च प्राप्तत्वात् परिसङ्ख्या इति उच्यते। इति तेषां त्रीणामपि लक्षणम् उक्तं भवति। यद्यपि परिसङ्ख्यायां नियमे च स्वार्थहानिः प्राप्तबाधः परार्थकल्पना चेति दोषत्रयं तथापि अनन्यगत्या स्वीक्रियते इति। अनन्यगत्या स्वीक्रियते इति वृत्ताः। यद्यपि नियमे परिसङ्ख्यायां च, नियमे परिसङ्ख्यायां च इति अत्र उच्यते। वस्तुतः दोषत्रयं परिसङ्ख्यायामेव उच्यते, न तु नियमे उच्यते। अत्र सामान्येन द्वयोरपि एकत्वेन ग्रहणात् उच्यते। नियमे परिसङ्ख्यायां च दोषत्रयं वर्तते। कीदृशं दोषत्रयं? स्वार्थहानिः प्राप्तबाधः परार्थकल्पना चेति। प्राप्तहानिः, प्राप्तस्य हानिः, कुत्र प्राप्तस्य हानिः? प्राप्तबाधः, स्वार्थहानिः। स्वार्थहानिः कुत्र? पञ्चपञ्चनखाः भक्ष्याः इत्यत्र स्वार्थहानिः। कथं तत्र स्वार्थहानिः स्यात्? पञ्चपञ्चनखाः भक्ष्याः इत्येव उच्यते, तथा च तेषां भक्षणं विधीयते एव। तथा च कथं स्वार्थहानिः इति चेत् पञ्चपञ्चनखा भक्ष्याः इति वाक्यश्रवणे अस्माकं बुद्धिः एवं प्रवर्तते। कथं? पञ्चपञ्चनखानां भक्षणं विधीयते इति। वस्तुतः तस्य अर्थः न तथा। पञ्चपञ्चनखाः भक्ष्याः इति अर्थः नास्ति, अपि तु पञ्चपञ्चनख इतरेषां भक्षणाभावः तत्र उच्यते। अतः उच्यते स्वार्थहानिः इति। स्वार्थहानिः पञ्चपञ्चनखाः भक्ष्याः इति उच्यते, परन्तु तत्र कीदृशार्थः नास्ति। तेषां भक्षणं कर्तव्यम् इत्यादि अर्थः नास्ति। अतः स्वार्थहानिः शब्दे श्रुते वाक्ये श्रुते यस्य अर्थस्य प्रतीतिः तत्र वर्तते, तादृश अर्थः तत्र नास्ति। अतः स्वार्थहानिः। प्राप्तबाधः, प्राप्तबाधः क्षुत्प्रतिघातार्थं सर्वेषां जन्तूनां भक्षणं प्राप्तम्। तत्र पञ्चपञ्चनखाः भक्ष्याः इत्युक्तौ इतरेषाम् अभक्षणम्। अतः प्राप्तहानिः। किं प्राप्तं? सर्वेषां जन्तूनां भक्षणं प्राप्तं। यदि बुभुक्षा अस्ति तर्हि तत्र सर्वेषां जन्तूनां भक्षणं प्राप्तं। तत्र पञ्चपञ्चनखाः भक्ष्याः इति नियमे कृते तु इतरेषां भक्षणं न कर्तव्यम् इत्यतः प्राप्तबाधः। तृतीयः परार्थकल्पना। कथं परार्थकल्पना? प्रथमवाक्ये एव पञ्चपञ्चनखाः भक्ष्याः इत्युक्तौ श्रुतः अर्थः कः? पञ्चनखानां भक्षणमेव श्रुतः अर्थः। पञ्चपञ्चनखाः भक्ष्याः इत्युक्तौ तेषां भक्षणं कर्तव्यम् इत्येव श्रुतः अर्थः। परन्तु तस्य वस्तुतः अर्थकः? इतरेषां भक्षणं न कर्तव्यमिति। एव शब्दम् तत्र आसीत् तर्हि पञ्चपञ्चनखाः एव भक्ष्याः इति स्यात्। इदानीम् एव शब्दः नास्ति। तथा अतः पञ्चपञ्चनखाः भक्ष्याः इत्युक्तौ तेषां भक्षणं
कर्तव्यम् इति अर्थबोधः स्यात्। परन्तु तत्र पञ्चपञ्चनखाः एव भक्ष्याः, इतरे अभक्ष्याः इत्यर्थस्य प्रतीतिः। अतः परार्थकल्पना, यस्य अर्थस्य श्रवणं ततो अन्यस्य अर्थस्य कल्पना, परार्थस्य कल्पना इति। स्वार्थहानिः प्राप्तबाधः परार्थकल्पना इति दोषत्रयं तत्र नियमे परिसंख्यायां च वर्तते। तथापि स्वीकार्य एव इति वृत्तः। कुतः स्वीकार्य एव? स्वीकाराभावे दोषः। पञ्चपञ्चनखाः इत्यनेन पञ्चनखाः भक्ष्याः एव इति बोधः जायते, तर्हि तत्र दोषः। तत्र दोषः कुतः दोषः? अत्र नियमः क्रियते पञ्चपञ्च नख इतरजन्तूनां भक्षणनिषेधार्थमेव पञ्चपञ्चनखा भक्ष्याः इत्युच्यते। तथा च मांसभक्षणं वर्ज्यं यदि साहचर्यबलात् आवश्यकं तर्हि पञ्चपञ्चनखा भक्ष्याः इत्युच्यते। एवं च पञ्चपञ्चनखा भक्ष्याः इत्यस्य नियमत्वस्वीकाराभावे दोषः। नियमत्वस्वीकाराभावे कः दोषः? सर्वस्मिन्नपि काले यत्र यत्र बुभुक्षा जायते तत्र सर्वत्रापि किं स्यात्? एतेषां जन्तूनां भक्षणं स्यात्। अतः तत्र नियमः आवश्यकः। यद्यपि दोषः वर्तते तथापि नियमः आवश्यकः इति वृत्तैः उच्यते इति। तेषां त्रिविधानां दोषाणां तत्र त्रिविधाः दोषाः इत्युक्तं। तादृशदोषाः परिसंख्यायामेव भवन्ति वस्तुतः, परन्तु अत्र उच्यते नियमे परिसंख्यायां च एते दोषाः वर्तन्ते इति। नियमे परिसंख्यायां च एते दोषाः वर्तन्ते इति तत्र उक्तम्। उक्तार्थ एव अन्येन प्रकारेण मया उच्यते। श्रुतार्थस्य परित्यागात् अश्रुतार्थप्रकल्पनात् प्राप्तस्य बाधादित्येवं परिसंख्या त्रिदूषणा इति। परिसंख्यायाः एव त्रिदूषणत्वम् उक्तं। कथं? श्रुतार्थस्य परित्यागात् अश्रुतार्थप्रकल्पनात् प्राप्तस्य बाधात् इत्येवम्। श्रुतार्थस्य परित्यागात् किं? श्रुतार्थस्य परित्यागः कः? श्रुतार्थः कः? पञ्चपञ्चनखाः भक्ष्याः, पञ्चपञ्चनखानां भक्षणं कर्तव्यम् इति श्रुतार्थः। तस्य श्रुतार्थस्य परित्यागः कुतः? परित्यागः पञ्चपञ्चनखानां भक्षणं न विधीयते, अपि तु इतरेषां भक्षणं निवर्तते इत्यतः श्रुतार्थस्य परित्यागः। तदेव उच्यते अश्रुतार्थप्रकल्पनं। तस्य श्रवणं कस्य श्रवणं नास्ति? पञ्चपञ्चनख इतरेषां भक्षणं न कर्तव्यम् इति इत्यस्य श्रवणं नास्ति, अश्रुतं वर्तते तत्, तस्य प्रकल्पनम्। अश्रुतार्थः स्वीक्रियते। पञ्चपञ्चनखाः भक्ष्याः इत्येव श्रूयते, इतरेषां भक्षणं न कर्तव्यमिति न श्रूयते। परन्तु लब्धः अर्थः कः? तेषां भक्षणं न कर्तव्यम्, इतरेषां भक्षणं न कर्तव्यम् इति। तथा च श्रुतस्य परित्यागः वर्तते, अश्रुतस्य स्वीकारः च वर्तते इति द्विधा दोषः। पुनः प्राप्तस्य बाधा। क्षुत्प्रतिघातार्थं सर्वेषां जन्तूनां भक्षणं प्राप्तं, पञ्चपञ्चनखाः भक्ष्याः इत्युक्तौ तु इतरेषां भक्षणं प्राप्तं निवर्तते इति प्राप्तस्य हानिः पूर्वोक्त एव तदा कारिकारूपेण उच्यते इत्येव। एवं श्रुतार्थस्य परित्यागः, अश्रुतार्थस्य प्रकल्पनं, प्राप्तस्य बाधः इत्येवं परिसंख्यायाः एव त्रिदूषणम् उक्तं, न तु नियमस्य। तथापि वैयाकरणानां मते परिसंख्या
नियमः च समानार्थकः इति परिसंख्यायां नियमे च दोषत्रयम् इत्युक्तं। परिसंख्यायां नियमे च दोषत्रयम् इत्युक्तम्। तदत्र उच्यते पञ्चपञ्चनखाः इत्यस्य नियमत्वेन भाष्ये व्यवहृतत्वात् अन्यनिवृत्तिरूप फलेन ऐक्यात् च नियमपदेन परिसंख्यापि व्याकरणे गृह्यते इति संक्षेपः। पञ्चपञ्चनखाः भक्ष्याः इति परिसंख्यायाः उदाहरणत्वेन इदानीम् उक्तम्। दोषत्रयं च परिसंख्यायाः एव उक्तम्। अत्र तु ग्रन्थकारेण नागेशेन परिसंख्यायां नियमे च दोषत्रयम् इति च उक्तं। तत् कथम् इति चेत् तस्य समाधानम् अत्र उक्तं। पञ्चपञ्चनखा इत्यस्य नियमत्वेन भाष्ये व्यवहृतत्वात् पञ्चपञ्चनखाः भक्ष्याः इत्यस्य नियमत्वेन भाष्ये व्यवहारः दृश्यते। तत्र पूर्वोक्तं पञ्चपञ्चनखाः भक्ष्याः इत्युक्ते गम्यते एतद् अन्यः अभक्ष्याः। पञ्चपञ्चनखाः इत्युक्ते अन्यः अभक्ष्यः इति नियम्यते इत्युक्तं भाष्यकारेण। अन्यः अभक्ष्यः इति नियम्यते इति, अथवा पञ्चपञ्चनखाः एव भक्ष्याः इति नियम्यते, एवमेव दोषः। पञ्चपञ्चनखाः एव भक्ष्याः इति नियम्यते। एवञ्च भाष्यकारवाक्येन पञ्चपञ्चनखाः भक्ष्याः इत्यस्य नियमत्वमेव लभ्यते। यद्यपि मीमांसायां पञ्चपञ्चनखाः भक्ष्याः इत्यस्य तत्र परिसंख्यात्वेन व्यवहारः, तथापि भाष्यकारेण पञ्चपञ्चनखाः भक्ष्याः इति नियम्यते एवेति नियम्यते इत्युक्तत्वात् भाष्यकारवाक्यादेव तत्र नियमः अस्ति। तथा च नियमः परिसंख्या च तुल्यार्थकः इति तत्र एवं भाष्यकारेण उक्तम्। कैयडेनापि पूर्वम् एव प्राप्तिरस्ति इत्यतः अप्राप्तेरभावात् विधित्वं नास्ति इत्युक्तम्। पञ्चपञ्चनखाः भक्ष्याः इत्यस्य अप्राप्तेरभावात् विधित्वं नास्ति, किन्तु नियम एव इत्युक्तम्। अप्राप्तेरभावात् विधित्वं नास्ति, अप्राप्तिः नास्ति। तत्र पञ्चपञ्चनखाः भक्ष्याः इत्यतः पूर्वं क्षुत्प्रतिघातार्थं सर्वेषां भक्षणं प्राप्तम्, अतः अप्राप्तिः नास्ति। अप्राप्तेरभावात् अत्यन्तम् अप्राप्तौ विधिः इत्युक्तः विधिलक्षणं तत्र नास्ति, तत्र विधित्वं नास्ति, नियम्यते इति भाष्यकारेण उक्तं। तथा च तत्र पञ्चपञ्चनखाः भक्ष्याः इत्येतद् नियमार्थम् इति कैयडेन उक्तम्। उद्योतकारेणापि अनेन ग्रन्थकारेण नागेशेनापि तत्र उद्योते उक्तं, ननु परिसंख्यानियमयोः भेदः, परिसंख्याभेदयोः नियमः भेदः वर्तते। तत्र च अन्यत्र च प्राप्तौ परिसंख्येति गीयते, तत्र च अन्यत्र च प्राप्तिः वर्तते। कुत्र? पञ्चपञ्चनखाः भक्ष्याः इत्यत्र पञ्चनखे भक्षणप्राप्तिः वर्तते, इतरेषु अपि भक्षणप्राप्तिः वर्तते, अतः तत्र च अन्यत्र च प्राप्तौ परिसंख्येति गीयते इत्युक्तरीत्या पञ्चपञ्चनखाः भक्ष्याः इत्येतद् परिसंख्या एव भवति, ननु च इयं परिसंख्या न तु नियमः इति पूर्वपक्षम् उक्त्वा परिसंख्यायां नियमे च इतरनिषेध एव क्रियते इत्यनेन इतरस्य निषेधः उभयत्रापि तुल्यम् इत्यतः भाष्यकारेण वैयाकरणैः नियमः परिसंख्या च तुल्यत्वेन गृह्यते, एकार्थत्वेन गृह्यते इति। अतः प्रामाण्यमुक्तं भाष्यकारप्रामाण्यं वर्तते, विधित्वं नास्ति इति
कय्यडस्य प्रामाण्यं वर्तते इदं परिसंख्यायाः उदाहरणं खलु इत्याशङ्क्य न परिसंख्यापि व्याकरणे नियमशब्देन उच्यते इति नागेशस्यापि वचनं प्रमाणं भवति। तदेव अत्रापि पुनः उच्यते भाष्यव्यवहृतत्वात् अन्यनिवृत्तिरूपफल ऐक्येन। अन्यनिवृत्तिरूपफल ऐक्यं नियमस्य फलम् अन्यनिवृत्तिरेव। नियमस्य फलम् अन्यनिवृत्तिरेव। तत्र पूर्वमेव उक्तं ऋतौ भार्यामुपेयात् हुतशेषं भक्षयेत् सौत्रामण्यां ग्रहं गृह्णीयात् इत्यादौ किमुक्तं नियमः इत्युक्तं। कथं नियमः? अन्यनिवृत्तिपूर्वकं नियमः क्रियते। पञ्चपञ्चनः भक्ष्याः इत्यत्रापि किं वर्तते? अन्यनिवृत्तिः वर्तते। पञ्चनखा एव भक्ष्याः, श्वमांसादीनां भक्षणं न कर्तव्यम् इति इतरनिवृत्तिरेव तत्रापि फलमुच्यते। एवञ्च यद्यपि नाम्नः भेदः वर्तते, नियमः परिसंख्या इति नाम्नः भेदः वर्तते, तथापि फलभेदः नास्ति। नियमस्य इतरव्यावृत्तिरेव फलं, परिसंख्यायाः अपि इतरव्यावृत्तिरेव फलम्। अतः व्याकरणे शास्त्रे परिसंख्यापि नियमपदेन उच्यते इति ग्रन्थकाराणाम् अभिप्रायः। परिसंख्या नियमः च अस्माकं मते एक एव, फले भेदभावात्, फलस्य तुल्यत्वात्। अतः पञ्चपञ्चनखा भक्ष्याः इत्येतत् नियम्यते इति नियमत्वेन व्याकरणग्रन्थेषु प्रतिपाद्यते, यद्यपि तस्य परिसंख्यात्वम् इतरेषां मते तथापि इति। एवं एवकारस्यापि एवकारशब्दस्यापि अर्थः उक्तः। अत्र इदम् अधिकं वक्तव्यम्। आरम्भे तावत् सर्वेषां निपादानां द्योतकत्वमुक्तं ग्रन्थकारेण। तत्र नैयायिकानां मते उपसर्गाः द्योतकाः, उपसर्गेतरनिपाताः वाचकाः इत्युक्तम्। अत्र तु उक्तरीत्या सर्वेषां निपातानां द्योतकत्वमेव उक्तं, न तु वाचकत्वम्। किन्तु नागेशेनैव शब्देन्दुशेखरे क्वचित् केचित् निपाताः द्योतकाः भवन्ति, अन्यत्र क्वचित् केचित् निपाताः वाचकाः अपि भवन्ति। तत्तद् सन्दर्भे तत्तद् कीदृश अर्थस्य आवश्यकता, कीदृशानां प्रयोगाणां साधुत्वं तदपेक्षया केषाञ्चित् निपातानां वाचकत्वं, केषाञ्चित् निपातानां द्योतकत्वम् इत्युक्तम्। आपर्वतात् इत्युच्यते। आपर्वतात् अत्र आ इति निपातस्य वाचकत्वम् आवश्यकम्। वाचकत्व अभावे पर्वतात् इति पञ्चमी निर्देशः असङ्गतः स्यात्। पर्वतात् आ इति पञ्चमी निर्देशः। पञ्चमी निर्देशस्य साधुत्वसिद्ध्यर्थम् आ इति निपातस्य किम् आवश्यकं? वाचकत्वम् आवश्यकम्। मादेव रक्षति इत्युच्यते। माता इव रक्षति, तत्र इवेति निपातस्य वाचकत्वम् आवश्यकम्। माता यथा रक्षति तद्वत् रक्षति इत्यर्थसिद्ध्यर्थं तत्र इव इति निपातस्यापि किम् आवश्यकं? वाचकत्वम् आवश्यकम्। शरैरुस्त्रैरिव उदीच्यान् उत्थरिष्यन् रसानि वा इत्यत्र तु रघुवंश श्लोके शरै उत्थरिष्यन् रसानि वा इत्यादौ इव शब्दः द्योतकः। इव शब्दः द्योतकः। तस्य द्योतकत्वादेव
ഉസ്രൈः ശരൈः इति तत्र कारणत्व सिद्धिः शरैरुस्रैरिव उदीच्यान् शरैः इव उस्रैः रश्मिभिः इति तत्र तत्र कारणत्वसिद्ध्यर्थं तृतीयसिद्ध्यर्थं तत्र किम् आवश्यकं तत्र द्योतकत्वम् आवश्यकम् एवं च प्रयोग अनुसारं प्रकरण लघुमञ्जूषायामपि एवमेव उक्तं प्रयोगानुसारं तत्र तत्र क्वचित् वाचकत्वमपि आवश्यकम् एवञ्च सर्वेषां निपातानां द्योतकत्वमिति अत्र कथमुक्तम् इति चेत् नैयायिकैः यदुक्तम् उपसर्गाणां द्योतकत्वम् उपसर्ग इतरनिपातानां वाचकत्वम् इति यदुक्तं तद् मास्तु तादृशनियमः नास्ति इति उपसर्गः उपसर्ग इतरनिपातः इति वैचित्र्यं नास्ति इत्येव उक्तस्य अर्थः क्वचित् क्वचित् निपाताः वाचकाः अपि भवन्ति इति नागेशेन लघुमञ्जूषायाम् उक्तं शब्देन्दुशेखरेपि उक्तं तथापि अस्माभिः सामान्येन अङ्गीक्रियते निपाताः द्योतकाः निपातानाम् अर्थः अपि द्योत्यर्थः इति सामान्येन अङ्गीक्रियते इति इदं प्रकरणं समाप्तम् एवार्थस्य एव शब्दस्य अर्थप्रतिपादनपर्यन्तम्